अथाष्टाशीतितमः सर्गः। विभीषणवचः श्रुत्वा रावणिः क्रोधमूर्च्छितः अब्रवीत् परुषम् वाक्यम् क्रोधेनाभ्युत्पपात च। उद्यतायुधनिस्त्रिंशो रथे सुसमलङ्कृते कालाश्वयुक्ते महति स्थितः कालान्तकोपमः महाप्रमाणमुद्यम्य विपुलम् वेगवद्दृढम् धनुर्भीमबलो भीमम् शरांश्चामित्रणाशनान् तन्ददर्श महेश्वासो रथस्थः समलङ्कृतः अलङ्कृतममित्रघ्नो रावणस्यात्मजो बली हनूमत्पृष्ठमारूढमुदयस्थरविप्रभम् उवाचैनम् सुसंरब्धः सौमित्रिम् स विभीषणम् तांश्च वानरशार्दूलान् पश्यध्वम् मे पराक्रमम् अद्य मत्कार्मुकोत्सृष्टम् शरवर्षम् दुरासदम् मुक्तवर्षमिवाकाशे धारयिष्यथ संयुगे अद्य वो मामका बाणा महाकार्मुकनिःसृताः विधमिष्यन्ति गात्राणि तूलकाशिमिवानलः तीक्ष्णसायकनिर्भिन्नाञ्छूलशक्तिर्ष्टितोमरैः अद्य वो गमयिष्यामि सर्वानेव यमक्षयम् सृजतः शरवर्षाणि क्षिप्रहस्तस्य संयुगे जीमूतस्येव नदतः कस्थास्यति ममाग्रतः रात्रियुद्धे तदा पूर्वम् वज्राशनिसमैः शरैः शायितौ तौ मया भूयो विसंज्ञौ स पुरःसरौ स्मृतिर्न तेऽस्ति वा मन्ये व्यक्तम् यातोऽयमक्षयम् आशीविषसमम् क्रुद्धम् यन्माम् योद्धुमुपस्थितः तच्छ्रुत्वा राक्षसेन्द्रस्य गर्जितम् राघवस्तदा अभीतवदनः क्रुद्धो रावणिम् वाक्यमब्रवीत् उक्तश्च दुर्गमः पारः कार्याणाम् राक्षसत्वया कार्याणाम् कर्मणा पारम् यो गच्छति स बुद्धिमान् सत्त्वमर्थस्य हीनार्थो दुरवापस्य केनचित् वाचा व्याहृत्य जानीषे कृतार्थोऽस्मीति दुर्मते अन्तर्धानगतेनाजौ यत्त्वया चरितस्तदा तस्कराचरितो मार्गो नैष वीरनिषेवितः यथा बाणपथम् प्राप्य स्थितोऽस्मि तव राक्षस दर्शयस्वाद्य तत्तेजो वाचा त्वम् किम् विकत्थसे एवमुक्तो धनुर्भीमम् परामृश्य महाबलः ससर्जनिशितान् बाणानिन्द्रजित्समितिञ्जयः तेन सृष्टा महावेगाः शराः सर्पविशोपमाः सम्प्राप्य लक्ष्मणम् पेतुः श्वसन्त इव पन्नगाः शरैरतिमहावेगैर्वेगवान् रावणात्मजः सौमित्रिमिन्द्रजिद्युद्धे विव्याधशुभलक्षणम् सशरैरतिविद्धाङ्गो रुधिरेण समुक्षितः शुशुभे लक्ष्मणः श्रीमान् विधूम इव पावकः इन्द्रजित्वात्मनः कर्म प्रसमीक्ष्याभिगम्य च विनद्यसु महानादमिदम् वचनमब्रवीत् पत्रिणश्रितधारास्ते शरामत्कार्मुकच्युताः आदास्यन्तेऽद्य सौमित्रे जीवितम् जीवितान्तकाः अद्य गोमायुसङ्घाश्च श्येनसङ्घाश्च लक्ष्मणा गृध्राश्च निपतन्तु त्वाम् गतासुम् निहतम् मया क्षत्रबन्धुम् सदा नार्यम् रामः परमदुर्मतिः भक्तम् भ्रातरमद्यैव त्वाम् द्रक्ष्यति हतम् मया विस्रस्तकवचम् भूमौ व्यपविद्धशरासनम् हृतोत्तमाङ्गम् सौमित्रे त्वामद्य निहतम् मया इति ब्रुवाणम् सङ्क्रुद्धः परुषम् रावणात्मजम् हेतुमद्वाक्यमर्थज्ञो लक्ष्मणः प्रत्युवाचः वाग्बलम् त्यज दुर्बुद्धे क्रूरकर्मन् हि राक्षस अथ कस्माद्वदस्येतत् सम्पादय सुकर्मणा अकृत्वा कत्थसे कर्म किमर्थमिह राक्षस कुरु तत्कर्म येनाहम् श्रद्धेयम् तव कत्थनम् अनुक्त्वा परुषम् वाक्यम् किञ्चिदप्यनवक्षिपन् अविकत्थन् वधिष्यामि त्वाम् पश्य पुरुषादना इत्युक्त्वा पञ्चनाराचानाकर्णापूरिताञ्छरान् विजघान महावेगाल्लक्ष्मणो राक्षसोरसी सुपत्रवाजिता बाणाज्ज्वलिता इव पन्नगाः नैरऋतोरस्य भासन्त सवितूरश्मयो यथा
सशरैराहतस्तेन सरोषो रावणात्मजः सुप्रयुक्तैस्त्रिभिर्बाणैः प्रतिविव्याधलक्ष्मणम् स बभूव महाभीमो नरराक्षससिंहयोः विमर्दस्तु मुलो युद्धे परस्परजयैषिणोः विक्रान्तौ बलसम्पन्ना बुभौ विक्रमशालिनौ उभौ परमदुर्जेयावतुल्यबलतेजसौ युयुधाते तदा वीरौ ग्रहाविव नभो गतौ बलवृत्राविवहितौ युधि वै दुष्प्रधर्षणौ युयुधाते महात्मानौ तदा केसरिणाविव बहूनवसृजन्तौ हि मार्गणौघानवस्थितौ नरराक्षसमुख्यौ तौ प्रहृष्टावभ्ययुध्यता ततः शरान् दाशरथिः सन्धायामित्रकर्षणः ससर्ज राक्षसेन्द्राय क्रुद्धः सर्प इव श्वसन् तस्य ज्यातलनिर्घोषम् सश्रुत्वा राक्षसाधिपः विवर्णवदनो भूत्वा लक्ष्मणम् समुदैक्षत विवर्णवदनम् दृष्ट्वा राक्षसम् रावणात्मजम् सौमित्रिम् युद्धसंयुक्तम् प्रत्युवाच विभीषणः निमित्तान्युपपश्यामि यान्यस्मिन् रावणात्मजे त्वरतेन महाबाहो भग्न एष न संशयः ततः सन्धाय सौमित्रिः शरानाशी विशोपमान् मुमोच विशिखांस्तस्मिन् सर्पानिव विशोल्बणान् शक्राशनि समस्पर्शैर्लक्ष्मणेनाहतः शरैः मुहूर्तमभवन्मूढः सर्वसंक्षुभितेन्द्रियः उपलभ्य मुहूर्तेन संज्ञाम् प्रत्यागतेन्द्रियः ददर्शावस्थितम् वीरमाजौ दशरथात्मजम् सोऽभिचक्राम सौमित्रिम् रोषात् संरक्तलोचनः अब्रवीच्चैनमासाद्य पुनः सपरुषम् वचः किम् न स्मरसि तद्युद्धे प्रथमे मत्पराक्रमम् निबद्धस्त्वम् सह भ्रात्रा यदा युधि विचेष्टसे युवाम् खलु महायुद्धे वज्राशनिसमैः शरैः शायितौ प्रथमम् भूमौ विसन्ध्यौ स पुरःसरौ स्मृतिर्वा नास्ति ते मन्ये व्यक्तम् वायमसादनम् गन्तुमिच्छसि यन्माम् त्वमाधर्शयितुमिच्छसि यदि ते प्रथमे युद्धे न दृष्टो मत्पराक्रमः अद्य त्वाम् दर्शयिष्यामि तिष्ठेदानीम् व्यवस्थितः इत्युक्त्वा सप्तभिर्बाणैरभिविव्याधलक्ष्मणम् दशभिस्तु हनूमन्तम् तीक्ष्णधारैः शरोत्तमैः ततः शरशतेनैव सुप्रयुक्तेन वीर्यवान् क्रोधाद्विगुणसंरब्धो निर्बिभेद विभीषणम् तद्दृष्ट्वेन्द्रजिताकर्म कृतम् रामानुजस्तदा अचिन्तयित्वा प्रहसन्नैतत्किञ्चिदिति ब्रुवन् मुमोच च शरान् घोरान् सङ्गृह्य नरपुङ्गवः अभीतवदनः क्रुद्धो रावणिम् लक्ष्मणो युधि नैवम् रणगताः शूराः प्रहरन्ति निशाचर लघवश्चाल्पवीर्याश्च शराहीमे सुखास्तव नैवम् शूरास्तु युध्यन्ते समरे युद्धकाङ्क्षिणः इत्येवम् तद्ब्रुवन्धन्वी शरैरभिववर्षः तस्य बाणैः सुविध्वस्तम् कवचम् काञ्चनम् महत् व्यशीर्यतरथोपस्थे ताराजालमिवाम्बरात् विधूतवर्मा नाराचैर्बभूव सकृतव्रणः इन्द्रजित्समरे वीरः प्रत्यूषे भानुमानिव ततः शरसहस्रेण सङ्क्रुद्धो रावणात्मजः बिभेदसमरे वीरो लक्ष्मणम् भीमविक्रमः व्यशीर्यतमहद्दिव्यम् कवचम् लक्ष्मणस्य तु कृतप्रतिकृतान्योन्यम् बभूवतुररिन्दमौ अभीक्ष्णम् निःश्वसन्तौ तौ युध्येताम् तुमुलम् युधि शरसङ्कृत्त सर्वाङ्गौ सर्वतो रुधिरोक्षितौ सुदीर्घकालम् तौ वीरावन्योन्यम् निशितैः शरैः ततक्षतुर्महात्मानौ रणकर्म विशारदौ बभूवतुश्चात्मजये यत्तौ भीमपराक्रमौ तौ शरौघैस्तथा कीर्णौ निकृत्तकवचध्वजौ सृजन्तौ रुधिरम् चोष्णम् जलम् प्रस्रवणाविव शरवर्षम् ततो घोरम् मुञ्चतोर्भीमनिस्वनम् सासारयोरिवाकाशे नीलयोः कालमेघयोः तयोरथ महान् कालो व्यतीयाद्युध्यमानयोः
न च तौ युद्धवैमुख्यम् क्लमम् चाप्युपजग्मतुः अस्त्राण्यस्त्रविदाम् श्रेष्ठौ दर्शयन्तौ पुनः पुनः शरानुच्चावचाकारानन्तरिक्षे बबन्धतुः यपेतदोषमस्यन्तौ लघुचित्रम् च सुष्ठु च उभौ तुतुमुलम् घोरम् चक्रतुर्नरराक्षसौ तयोः पृथक् पृथक् भीमः शुश्रुवेतलनिस्वनः सकम्पम् जनयामास निर्घात इव दारुणः तयोः सभ्राजते शब्दस्तथा समरमत्तयोः सुघोरयोर्निष्टनतोर्गगने मेघयोरिव सुवर्णपुङ्खैर्नाराचैर्बलवन्तौ कृतव्रणौ प्रसुश्रुवाते रुधिरम् कीर्तिमन्तौ जये धृतौ ते गात्रयोर्निपतिता रुक्मपुङ्खाः शरायुधी असृग्दिग्धा विनिष्पेतुर्विविशुर्धरणीतलम् अन्ये सुनिशितैः शस्त्रैराकाशे सञ्जघट्टिरे बभञ्जुश्चिच्छिदुश्चैव तयोर्बाणाः सहस्रशः स बभूवरणो घोरस्तयोर्बाणमयश्च यः अग्निभ्यामिव दीप्ताभ्याम् सत्रे कुशमयश्च यः तयोः कृतव्रणौ देहौ शुशुभाते महात्मनोः सुपुष्पाविव निष्पत्रौ वने किंशुकशाल्मली चक्रतुस्तुमुलम् घोरम् सन्निपातम् मुहुर्मुहुः इन्द्रजिल्लक्ष्मणश्चैव परस्परजयैषिणौ लक्ष्मणो रावणिम् युद्धे रावणिश्चापि लक्ष्मणम् अन्योन्यम् तावभिघ्नम् तौ न श्रमम् प्रतिपद्यताम् बाणजालैः शरीरस्थैरवगाढैस्तरस्विनौ शुशुभाते महावीर्यौ प्ररूढाविव पर्वतौ तयोरुधिरसिक्तानि संवृतानि शरैर्भृशम् बभ्राजुः सर्वगात्राणि ज्वलन्त इव पावकाः तयोरथ महान् कालो व्यतीयाद्युध्यमानयोः न च तौ युद्धवैमुख्यम् श्रमम् चाप्यभिजग्मतुः अथ समरपरिश्रमम् निहन्तुम् समरमुखेष्वजितस्य लक्ष्मणस्य प्रियहितमुपपादयन् महात्मा समरमुपेत्य विभीषणोऽवतस्थे इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 88तमः सर्गः।